सर्वेभ्यः लघुसिद्धान्तकौमुद्याः अस्मिन् अभ्यासचर्चावर्गे सर्वेषां स्वागतम्। अद्य शारदा भगिनी नास्ति, अतः मया एव अत्र उपस्थीयते। मङ्गलं कृत्वा आरम्भं कुर्मः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अयादिसन्धेः अभ्यासाः कर्तव्यः किल। एचोयवायावः इत्यनेन एचः स्थाने अचि परे अय् अव् आय् आव् एते आदेशाः भवन्ति। तत्र सन्धीनां योजनं कथं, विभजनं कथम् इति आदौ पश्यामः। ततः अग्रे ह्यः यदधीतं तद्विषये पश्यामः परह्यः। ये वक्तुम् इच्छन्ति हस्तमुन्नयन्तु। अहम् अखिला सुरेश। नमस्ते महोदय। हाँ, बो योगः अति, अत्र इब् योगः वो योगः अति इति भवति। यचोयवायावः इत्यनेन सूत्रेण ओकारस्य स्थाने अव् आदेशः भवति। तदनुसृत्य इब् योगः अव् योगः अति भवति इति भवति। तत्र यथा संख्या उदेशः समानाम् इत्यनुसृत्य संख्याक्रमेण ओकारस्य स्थाने अव् आदेशः भवति। हाँ, सम्यक्। सो भो अति, तत्र ओकारस्य अचिपरे अवादेशः एचोयवायावः इति, तेन भवति इति रूपम्। सम्यक्, धन्यवादाः। भुवनेश्वरी शङ्कर। श्रूयते वा भगिनी? नमस्ते आमां। भगिनी। हाँ, रमे योगः आ, रम ए आ, एचोयवायवः इत्यनेन आकारे परे एकारस्य अयादेशः भगिनी। अनन्तरं रम ऐ आ रमया इति रूपं भवति। सम्यक्। सो रमे आ एकारस्य एचोयवायावः इत्यनेन अयादेशे रमया इति रूपम्। सम्यक्। चम्बकलक्ष्मी। यस मैडम, नमस्ते भगिनी। रै रै औ रै इर् प्लस ऐ प्लस औ ऐ एचः एचो अयवायः इति सूत्रेण संहितायां सत्याम् एचः स्थाने ऐकारस्य स्थाने अचि परे औकारे परे आय् आदेशः भवति। यथा संख्याम् अनुदेशः समानं परिभाषा सूत्र अनुसारेण एचः एवो ऐ औ वर्णानां स्थाने क्रमेण ऐ औ ऐ औ क्रमेण आदेशः भवति। अतः ऐकारस्य स्थाने आय् आदेशः भवति। इर् प्लस ऐ प्लस औ इस् इर् प्लस ऐ प्लस औ रयौ इति रूपं निष्पन्नम्। अन्तिमं रूपं किम्? इर् प्लस ऐ प्लस औ रयौ। ऐकारस्य कः आदेशः? औ सारी रवौ ए ओ ऐ औ आय् सारी अव आय् आय् प्लस औ रायौ। सम्यक्, रायौ इति रूपम्। ऐकारस्य आयादेशः रायौ। राः रायौ रायः इति रै शब्दस्य प्रथमाविभक्तौ द्विवचने रूपं रायौ, ऐकारस्य आयादेशः। सम्यक्। DN उमा।
अस्तु भगिनि, श्रूयते वा? आम् आम् आश्रे आमः एचोयवायवः इत्यनेन एकारस्य ऐ इति आदेशः भवति। आश्र ऐ आमः आश्रयामः सम्यक् रूपस्य आश्रयामः। उत्तमम्। श्री धातुः आ उपसर्गः आश्रयति लट्लकारे उत्तमपुरुषे बहुवचनम् आश्रयामः। अग्रे गीता एम चंद्रशेखर। श्रूयते वा भगिनि? पौ प्लस अकः प औ अकः एचोयवायवः इत्यनेन अकारे परे आवादेशः प आव् अकः पावकः। सम्यक्। औकारस्य आवादेशे पावकः। उत्तमम्। अग्निः इत्यर्थः। पुनाति, that which purifies, is Agni, Pavakah. Kaushilal, you have to unmute yourself. Lakshmi Narayanan. नमस्ते भगिनी। सीते आगच्छ एचोयवायावः इत्यनेन सूत्रेण एकारस्य स्थाने आकारे परे अयादेशः स्यात्। सीतयागच्छ। सीतयागच्छ। सम्यक्। सीतयागच्छ इति भवति। उत्तमम्। अग्रे अग्रिम अभ्यासे यथा दत्तं पदान्ते सीते इति पदान्ते अस्ति इत्यतः अत्र लोपस्य सम्भवः अस्ति, किन्तु अस्मिन् अभ्यासे तु केवलं एचोयवायावः इत्येव पाठितम् इत्यतः एवमेव भवितुम् अर्हति। वस्तुतः अत्र लोपशाकल्यस्य इत्यनेन यकारस्य लोपे कृते सीत आगच्छ सीतयागच्छ इति रूपद्वयं भवति। लीलावती, yes. Leelavati S. Please unmute yourself. श्रूयते वा? आम्। एचोयवायावः इत्यनेन सूत्रेण तस्मै ऐकारस्थाने उकारे परे आय् इति आदेशः भवति। तस्मा आय् उवाच तस्मायुवाच। सम्यक्। तस्मायुवाच ऐकारस्य आय् आदेशः। उत्तमम्। महालक्ष्मी। नमस्ते भगिनि। एचोयवायावः इति सूत्रेण औकारस्थाने उकारे परे आव् इति भवति। अतः तावुभौ। सम्यक्। तावुभौ। तौ उभौ आवादेशे तावुभौ इति रूपम्। धन्यवादः। उत्तमम्। मैथिली रामस्वामी। नमस्ते भगिनी। प्रभो उदारः। अत्र प्रभ योगः ओ योगः उदारः। एचोयवायावः इति सूत्रेण ओकारस्य स्थाने अव् आदेशः भवति ऊपरे। अतः प्रभयोगः अव्योगः उदारः प्रभवुदारः अन्तिम पदं निष्पन्नं भवति। सम्यक्। प्रभवुदारः। उत्तमम्। धन्यवादः। अग्रिमम् पद्मनाभन अय्यर।
Padmanabhan Iyer, please unmute yourself. श्रूयते? श्रूयते। एकारस्य स्थाने अकार इकार आदेशः भवति एचोयवायावः इति सूत्रेण उड्डै च इतुम् उड्डयितुम् इति सम्यक् एकारस्य अयादेशे उड्डयितुम् इति रूपं भवति। उत्तमम्। अत्र सन्धियोजने क्लेशः न स्यात् इति मन्ये। केवलं प्रथमस्य एका ए ओ ऐ औ एतेषां स्थाने सः आदेशः क्रियते चेत् उत्तरं प्राप्यते। अग्रिमः अभ्यासः। अत्र केऽपि प्रश्नाः सन्ति वा अस्मिन् अभ्यासे? एनी डौट्स्? अस्तु, तर्हि अग्रे गच्छामः। ससूत्रं सन्धिं विभजत। सन्धि विभजनं प्रज्ञा तेजस्वी। नमस्ते। नरा उदारौ। अत्र एचो यवायावः इत्यनेन सूत्रेण आवादेशस्य स्थाने औकारः भवति। नरौ प्लस् उदारौ। सम्यक्। सो आव इत्यस्ति। सामान्यतः सन्धि विभजने दृष्ट्वा झटिति पदद्वयम् अभिज्ञातुं शक्यते चेत् सरलं, नो चेत् कुत्र आव इत्यस्ति इति दृष्ट्वा आव इत्यस्य स्थानी भवति औकारः। अतः नर औ उदारौ नरौ उदारौ इति भवति। अग्रे प्रवीणा चौहान। नमस्ते। You muted yourself. नमस्ते। तस्यादि तस्या इयम् इदं तस्यै इदम् आय भवति। सम्यक्। सो तस्याय आय इत्यस्ति, तस्य ऐकारः स्थानि। सो तस्यै इदं तस्याइदं। सम्यक्। उत्तमम्। राघवेन्द्र पुरोहित। नमस्ते महोदय। नमस्ते महोदय, श्रूयते वा? वदतु। श्रूयते। अस्तु। अत्र ऐ अस्ति पदे श्रवण ऐ इयम् इति अस्ति। स्थानी अस्ति एकारः। स्थानी कुत्र अस्ति? ऐ कुत्र अस्ति? श्रवण ई किल अस्ति? ऐ नास्ति किल? ई एव अस्ति। सारी क्षम्यताम्। ई अस्ति, श्रवण ई अस्ति। ऐ इति स्थानी अस्ति एकारः। ऐ कुत्र अस्ति? ऐ नास्ति। ऐ एव नास्ति किल? ऐ एव नास्ति। अत्र अवकाशः नास्ति। ऐ नास्ति। अन्यः कः अस्ति आदेशः अत्र? अव इत्यस्ति किल? श्रव इत्यस्य अव अस्ति। अव इयम्। अस्तु भगिनि, क्षम्यताम्। श्रव। अत्र के वर्णाः सन्ति? श, शकारः, रेफः। यत्र क्लेशः अनुभूयते तत्र वर्णविभागः करणीयः। श र अ व। अग्रे किमस्ति? वकारादनन्तरं कः वर्णः अस्ति? न वकारादनन्तरं किमस्ति? श्रव न ईयम् अणीयम्। श्र
अव अणीयम् इत्यस्ति। अत्र स्थानी आदेशः कः? अव इति आदेशः। आदेशः स्थानीयः ओकारः। सम्यक्। तर्हि उत्तरं किम्? श्रो अणीयम्। सम्यक्। श्रो अणीयम् इति उत्तरम्। श्रो अणीयम्। आम्, सम्यक्। धन्यवादः। तर्हि अत्र श्र अव अणीयम्, अवादेशस्य स्थानी ओकारः, श्रो अणीयम् इति छेदः। तत्र श्रु धातुः श्रो इति भवति, अनीयर् प्रत्ययः श्रवणीयम् इति रूपम्। सम्यक्। अग्रे राजलक्ष्मी भगिनी। नमस्ते भगिनी। शयनम् श ऐ अनं शै अयनं शयनम्। उत्तरं किम्? शे अयनं शयनम्। शे अयनं वा? आम्, शे अयनं शयनम्। के वर्णाः सन्ति अत्र? श ऐ अनं शे अनं, क्षम्यताम्, शे अनं शे अनं शयनम्। उत्तमम्। अय अनम्, अय इत्यस्य स्थानी एकारः, शे अनं शयनम्। अत्र विशिष्य पदस्य मध्ये यदा अयादिसन्धिः भवति तत्र क्लेशः भवत्येव, यतोहि वयं पदं न जानीमः। अत्र पृथक् पृथक् पदं न भवति इत्यतः इन्स्टिङ्क्टिव्लि वक्तुं किञ्चित् क्लेशः भवति। The foolproof way of splitting it is to split it into letters. Sh, a, y, a, n, a, m. It seems a bit laborious in the beginning. Adau बहुकालः अपेक्षते इति स्यात्, किन्तु एवं क्रमेण कुर्मः चेत् गच्छता कालेन गेस् कर्तुमपि शक्यते। तदा अत्र क्लेशः न भवति। यत् अस्ति तत् तथैव लेखनीयम्। अय इत्यस्य स्थाने ए, शे अनं शयनम् इति शुद्धम्। सम्यक्। रामचन्द्रन्। Rama Ramachandran, please unmute yourself. नमस्ते भगिनी, श्रूयते वा? अग्रिमं भावयामि इति। इभ आव अयामि, आव् इत्यस्य स्थाने औकारः अस्ति, अतः भौ अयामि इति। सम्यक्, शुद्धमेव। भौ अयामि इति शुद्धम्। अन्यत् किमपि उत्तरम् अस्ति वा अत्र? Is it possible to have any other answer? अयकारस्य अपि कर्तुं शक्यते। एकार भावे अमि इति अपि, भावे आमि भावयामि इत्यपि कर्तुं शक्यते। वस्तुतः अस्य पदस्य उभयं शुद्धम्, उभयं भवत्येव। अत्र वस्तुतः किं भवति इति चेत्, यदा वयं भू धातुः अस्ति, भू धातोः इ णिच् इति प्रत्ययः, णिच् प्रत्ययं जानीमः किल, तत्र प्रेरणार्थे णिच् प्रत्ययः भवति। भू इ, तत्र णिच् प्रत्ययः अस्ति इत्यतः ऊकारस्य औकारादेशः आदौ भवति। भौ इ। इदानीम् एचो अयवायावः इत्यनेन आवादेशे कृते भावी इति निजन्तः धातुः,
निजन्ताः अपि धातवः भवन्ति यथा पठ इति धातुः पाठी इति निजन्तः धातुः एवं भू इति शुद्धधातुः भावी इति निजन्तधातुः तत्र यदा वयं प्रत्ययं कुर्मः तत्र आमि इति प्रत्ययः भवति तदा अत्र इकारस्य स्थाने एकारः भवति एतानि सूत्राणि वयम् अग्रे जानीमः बट दिस इज कॉमन गुणः इति उच्यते इकारस्य एकारः भावे आमि तत्र अयादेशः भवति भावयामि इति अत्र उकारस्य आवादेशः अपि अस्ति एकारस्य अयादेशः अपि अस्ति उभयं शुद्धं फॉर नाउ you can split it in either way atra tu ayadeshah dattah kintu bhau plus a plus ami iti likhyate chet tadapi shuddhameva धन्यवादः सम्यक् अग्रे रामनाथन R महोदय न श्रूयते बहु मन्दम् अस्ति ध्वनिः किञ्चित् उच्चैः वदति वा जयति अयदेशस्य स्थाने एकार भवति जे प्लस अति जयति सम्यक् अय इति आदेशः ज अय अति अयादेशस्य स्थानी एकारः अतः जे अति जयति जि धातुः तत्र इकारस्य एकारः भवति जे अति जयति सम्यक् अत्र केऽपि प्रश्नाः सन्ति वा अस्मिन् अभ्यासे णिच् प्रत्ययः कः इति प्रश्नः प्रायः अस्माकं कोविदवर्गे णिच् प्रत्ययस्य विवरणं दत्तम् अस्ति प्रेरणार्थे यः प्रत्ययः अस्ति सः णिच् इत्युच्यते सो उ प्लस ई डजन्ट बिकम भौ तत्र भू इत्यस्य भौ इति आदेशः वृद्धिः इत्युच्यते इट इज नॉट अ संधि कार्य सो हाउ डज भू बिकम भौ और हाउ डज भावी बिकम भावे हाउ डज जी बिकम जे all these are questions which will be answered in the तिङन्त प्रकरणं यदा वयं धातूनां रूपाणि जानीमः तत्र कथं भवति इति it is not a sandhi it is not that e plus a is becoming a the g dhatu tatra j iti bhavati bhu dhatuh tatra bhau iti bhavati tatra gunaha vruddhihi ityuchyate it is not the guna sandhi or vruddhi sandhi okay so there are further steps which are there in deriving any form from its original dhatu. Oh, there are 4 more questions. Yeah, I didn't see. Sorry. Yeah, we will do the other questions also. Before that, there seems to be a lot of confusion with bhavayami. See, basically we have bhavayami, right? So, bh, a, v, a, y, ami. Right, so for now we can say av is one adesha and then ay is the other adesha. We can either split both yadi ubhayoho vibhajanam kriyate av bhakarah asti av ityasya sthani asti okarah ay ityasya sthani asti ekarah ami so bho plus a plus ami sorry bhuna aukarah nato okarah av ityasya sthani aukarah atah bhau plus a plus ami this is the complete split of bhavayami bhau plus a becomes bhave bhave ami bhavayami ubhayam kriyate chet bhave bhau plus a plus ami iti uttaram bhavati okay so just
To say you can split bhau plus ayami is one thing, where you are not splitting this ayami, bhau plus ayami. Or if you take only ay and do it as a, then it will be bhave plus ami. For this stage, these are also acceptable answers because you have found only one sthani and you have not recognized the other sthani, which is okay. But the complete split would be this one. Bhau plus a plus ami, bhave ami bhavayami. Dvivaram atra echoyavayavaha ityasya उपयोगः भवति. एकत्र उकारस्य आवादेशः, अपरत्र एकारस्य अयादेशः. Okay. Okay. Where are the questions now? How to solve by understanding split? It is purely by following the steps. You don't need to understand in this particular case. As I said, if you have Shravaniyam, you don't need to know anything. Sh plus R plus A plus V, A, N, I, Y, A, M. So we just have to identify where is the sthani, which is Av. So Av is the sthani. Sorry, Av is the Adesha. Tasya sthane sthani bhavati okaraha. And then the rest we just retain as it is. So Shro Aniyam. Yadi kramashah kriyate tarhi tatra ज्ञातव्यम् इति नास्ति. किन्तु अनीयार् प्रत्ययः तु सामान्यतः ज्ञायते एव. Okay. Okay. अत्र अणीयम् इति लेखनीयं वा अनीयम् इति लेखनीयं वा इति प्रश्नः. इदानीं तु सन्धिच्छेदार्थं यदस्ति तदेव लेखनीयं. तत्र नकारस्य नकारं लिखामः चेत् कथं तत्र नकारः आगतः इति प्रश्नः भवति. अतः तद्विषये इदानीं चिन्तनीयं नास्ति. तत्र यदस्ति तदेव लिखामः. केवलं सन्धिच्छेदः एव इदानीं क्रियते. Okay. So if you write this as Shro Aniyam, it will be definitely confusing because you don't know how the Na became Na or how the Na became Na. Natvasya vishaye agre vayam jnasyamah. अन्यः कश्चित् प्रश्नः श्रवणे इयम् इति भवति वा इति. तत्र किं भवति? श्रवणय इयम्. श्रवणय्यम् इति रूपं भवति. श्रवणीयम् इति रूपं न भवति. अतः तत् रूपं तत् न शुद्धम्. ओके. अग्रे गच्छामः. इतोपि केचन प्रश्नाः सन्ति. Atra, sorry, I thought that exercise was over. Agre Pavanaha. Ramanathan is. Oh. Naha. पौ भवति वा? पौ इति कथं भवति? पो नः तत्र कथम् आदेशः? सम्यक्. पो
अनः पवनः। तत्र प अव अनः इत्यस्ति अवादेशस्य स्थानी ओकारः। पो अनः पवनः। यदि पौ अस्ति तर्हि पावनः इति भवति, तदपि रूपम् अस्ति, तत्र प्रत्ययः भिन्नः भवति, अतः एकत्र पो अपरत्र पौ। सो पो अनः पवनः, पौ अनः पावनः। सम्यक्। रूपसुधा आर्। नमस्ते महोदय, श्रूयते वा? नायकः, नाय अकः, इन् आय अकः, आय स्थाने आय स्थाने ऐ आदेशः भवति, अतः नै नै अकः नै अकः भवति। सम्यक्। आय् इति आदेशः, आयादेशस्य स्थानी ऐकारः, अतः नै अकः नायकः। सम्यक्। अग्रे शारदा जी। नमस्ते, श्रूयते वा? विष्णवे, विष्णवे इति पदे औ इति अस्ति, विष्णो प्लस ए, विष्णवे। औ आदेशः स्थानी ओ, नो, विष्णो प्लस ए। सम्यक्। अवादेशस्य स्थानी ओकारः, विष्णो ए विष्णवे। सरिता जोशी। नमस्कारः। नाविकः, न अधिक आव अधिक इकः। अत्र एचो यवायावः आव आदेशे नौ इति ओ इति स्थाने भवति, औ इति स्थाने भवति, नौ अधिक इकः। नौ इकः नाविकः। सम्यक्। इदानीम् अग्रिमम् अत्र प्रश्नाः। सन्धिं कर्तुं धातूनां ज्ञानम् आवश्यकं वा नावश्यकम्? अत्र मया केवलं ज्ञानार्थं तत्र श्रु इति धातुः इति उच्यते। श्रु इति धातुः इति न ज्ञायते चेदपि तत्र सन्धिः कर्तुं शक्यते एव। If we just follow the process and see what are the letters, अवादेशस्य स्थानी ओकारः इति कर्तुं शक्यते। किन्तु गच्छता कालेन तत्र किं पदं किं न पदम् इत्यादि ज्ञानं तु निश्चयेन अपेक्ष्यते, नो चेत् तत्र विकल्पेन लोपः वा नित्यं लोपः वा इत्यादि ज्ञातुं न शक्यते। अग्रे एतत्तु शुक्रवासरस्य पाठस्य। अत्र विशिष्य अस्माभिः ज्ञातं यत् एचोयवायावः इत्यनेन अयादि आदेशं कृत्वा तदनन्तरं यदि पदान्ते सः आदेशः कृतः तर्हि लोपशाकल्यस्य इत्यनेन पदान्तयोः यवयोः वा लोपः अशिपरे इत्युच्यते। अतः यकार वकारयोः विकल्पेन लोपः भवति। तथा च रूपद्वयं भवति। यवयोः लोपे कृते एकं रूपं, लोपे अकृते अपरं रूपम्। अत्र यत्र संभवति तत्र रूपद्वयम् अपि वक्तव्यं भवति। यदि पदान्तत्वं नास्ति तदा तु एकमेव रूपं भवति। ओके। ते आगच्छन्ति। श्रीगीता। नमस्ते। ते आगच्छन्ति इति रूपमस्ति। एचो यवायावः इति सूत्रेण एकारस्य स्थाने ऐ आदेशः भवति। तेन पै आगच्छति इति पदं लभ्यते। तदनन्तरं
लोपः शाकल्यस्य इति सूत्रेण आपूर्वकः अनन्तरम् अशि परे यकारः अस्ति, यकारः लोपः भवति, तेन त आगच्छन्ति इति रूपं भवितुम् अर्हति विकल्पेन। तेन त आगच्छन्ति अथवा तै आगच्छन्ति इति रूपद्वयं भवति। सम्यक्। अयादेशः एकारस्य, तत्र यकारस्य लोपे त आगच्छन्ति इति एकं रूपं, लोपः न भवति चेत् तयागच्छन्ति इति अपरं रूपं। सम्यक्। श्रीहरि श्रीराम श्रुत्यम् वदतु। बाल् औ इह औकारस्य स्थाने एचोयवायावः इति सूत्रेण आवादेशः भवति। बाल् आव् इह लोपशाकल्यस्य इत्यनेन विकल्पेन पदान्तस्य वकारस्य लोपः भूत्वा बाला इह उत बालाविह। सम्यक्। आवादेशः लोपे कृते बाला इह, लोपस्य अभावे बालाविह इति रूपद्वयम्। अग्रिमं तस्मै एव। सुधा श्रीकांत। नमस्ते महोदय। अत्र तस्म प्लस ऐ प्लस एव ऐकारस्य स्थाने आव् इति भवति एचोयवायावः इत्यनेन सूत्रेण। किं भवति? ऐकारस्य स्थाने आव् आव् न ऐ भवति। एकं रूपं तस्मा एव, तदनन्तरं लोप शाकल्यस्य इत्यनेन सूत्रेण तस्मा एव इति रूपद्वयं भवति। आयादेशः लोपे कृते तस्मा एव, लोपाभावे तस्मा एव इति रूपम्। सम्यक्। उमादेवी डी। नमस्ते भगिनी। जे अनीयं यकारस्थाने ऐ आदेशः भवति। ज प्लस ऐ प्लस अनीयं एचो यवायावः इति सूत्रेण। सो लोपशाकल्य सो जे अनीयं ज लोपशाकल्यस्य इति यकार लोपः कृते जानीयम् अथवा वितौट् लोप जयनीयम्। जयनीयम् इति लोपः कदा भवति? ज ऐ यकारस्थाने भवति। सर्वदा न भवति, तत्र पदान्ते अस्ति चेदेव किल भवति। अत्र अनीयं जयनीयम् इति एकमेव पदं, पृथक् पृथक् पदं न। तत्र जे इत्यस्य अर्थः नास्ति किल, अनीयम् इत्यपि पृथक् पदं न। अतः अत्र लोपः न भवति। जयनीयम् इति एकमेव रूपं भवति। जय अनीयं जयनीयम् इत्येव रूपम्। सम्यक्। हा, उमेश आनंद। नमस्ते भगिनी। अत्र ओकारस्य अवादेशः भूत्वा एचो अयवायवः इति सूत्रेण वटौ आगच्छ इति भवति। अनन्तरं लोपशाकल्यस्य इत्यनेन वकारस्य लोपं भूत्वा वट आगच्छ इति भवति। सम्यक्। वटो आगच्छ, अवादेशः वटव् आगच्छ। वटो, हे वटो आगच्छ, पृथक् पृथक् पदं।
आदौ तत् द्रष्टव्यं पृथक् उभयोः पदयोः अर्थः अस्ति वा पदं नाम किं सुबन्तं तिङन्तं वटो इति तु वटु इत्यस्य सम्बोधनम् इति ज्ञातव्यम् अतः अत्र पदद्वयम् अस्ति इत्यतः अत्र लोपशाकल्यस्य इत्यनेन लोपः भवति वट आगच्छ लोपः न भवति चेत् वट वागच्छ इति रूपद्वयं भवति सम्यक् अग्रे वरुण वर्मा नमस्ते भगिनी श्रूयते वा हाँ रमे प्लस आरोह रमे इति रमा शब्दस्य संबोधनम् अतः पदमस्ति एचो अयवयावः इति अनेन सूत्रेण एकारस्य स्थाने ऐ आदेशः भवति लोपाभावे रमयारोह इति रूपं सिद्ध्यति लोपः शाकल्यस्य इति अनेन सूत्रेण विकल्पेन यकारस्य लोपः भवति तदा रम आरोह इति सिद्ध्यति सम्यक् उत्तमं सो रमय आरोह अयादेशः लोपे कृते रम आरोह नो चेत् रमयारोह सम्यक् अग्रे वासुदेवन नायर Vasudevan Nair, please unmute yourself. Go yoga ye o g o ye o इत्यस्य स्थाने अव आदेश गव गव योगं ये गवे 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 इति रूपं लोपः भवति वा न लोपः यतः ये प्रत्ययः अस्ति सत्यं सम्यक् अत्र गो इति भिन्नं पदम् ए इति भिन्नं पदं न सुबन्तं न वस्तुतः उभयं योजयित्वा ए इति प्रत्ययः योजनेन एव गवे इति पदं भवति अतः अत्र लोपशाकल्यस्य इत्यस्य प्रसक्तिः नास्ति गवे इति एकमेव रूपम् विजयलक्ष्मी आर् नमस्ते भगिनी ते ऊचुः एकारस्य स्थाने अय आदेशः एचो यवायावः इति सूत्रेण तय ऊचुः तयूचुः लोपशाकल्यस्य कृत्वा त ऊचुः सम्यक् परन्तु इति भिन्नं भिन्नपदम् ऊचुः इति भिन्नपदम् ऊचुः इति भिन्नं पदम् अतः ते ऊचुः इत्यत्र तयूचुः त ऊचुः इति रूपद्वयं भवति प्रश्नः अस्ति वा नास्ति न परन्तु इति किमपि वक्तुम् आरब्धवती क्षम्यतां मया मध्ये उक्तं किमपि नास्ति नास्ति अस्तु सम्यक् सो ते ऊचुः ऊचुः इति लिट्लकाररूपम् उक्तवन्तः इत्यर्थः अग्रे दीपा शंकर दीपा शंकर प्लीज नमस्ते श्रूयते वा डै प्लस अकः डायकः आय् आदेशः भवति एचो यवायावः इति सूत्रेण डायकः डै इति पदं नास्ति लोपशाकल्यस्य न सिद्ध्यति न भवति
तत्र डै अकः इति पृथक् पृथक् पदं न, अतः लोपशाकल्यस्य इति न भवति, डायकः इति एकमेव रूपं भवति। सम्यक्। अग्रे एन् गणेशन्। श्रूयते वा? श्रूयते। तत्र उभौ प्लस् अपि, उभौ औकार अस्ति, औकारस्थाने आव् आदेशः भवति, अतः उभावपि एकः। उभौ अपि द्वौ अपि भिन्न भिन्न पदौ पदे, अतः साकल्य लोपः अपि भवति, अतः उभा अपि इति अन्य रूपम्। सम्यक्। सो उभावपि लोपे कृते उभा अपि, अकृते उभावपि इति रूपद्वयमपि भवति। सम्यक्। अग्रे सन्धि विभजनं। पूर्णिमा। पूर्णिमा भगिनी, प्लीज अनम्यूट योरसेल्फ। शारदा शेषाद्रि मैम। नमस्कार मैम। धेनवे एचोयवायावः इति सूत्रेण ओकारस्य स्थाने सॉरी मैम औ becomes o, अवादेशस्य स्थाने ओकारः। सो अवादेशस्य स्थाने ओकारः न भवति। एचोयवायावः इत्यनेन ओकारस्य स्थाने एव अवादेशः। सो व्हेन वी आर टेकिंग द रिवर्स वी से औ इति आदेशः कृतः अस्ति, तस्य स्थानी भवति ओकारः। उत्तरं किम्? धेनो प्लस ए। सम्यक्। सो धेनव ए, अवादेशस्य स्थानी ओकारः, अतः धेनो ए इति रूपम्। And लोपशाकल्यस्य is not applicable because a is not a pada. सम्यक्. So it is not two different words, it is a single word, अतः लोपशाकल्यस्य इति न भवति। सम्यक्। Thank you, ma'am. अन्ये केऽपि वक्तुम् इच्छन्ति? यैः एतावता न उक्तम्। Please raise your hands if you have not. Yes, Veena Honnatti. Yes, namaskara bhagini. Griha asit, gruhau asit, gruhasit, gruhau sit. What is the answer? Gruhau yoge sit. Okay. Okay, let us see. Atra kim asti? So wherever there is this, so grih akaraha, right? So akaraha asti, and we see that there is a lopa. Prathak prathak asti ityataha atra lopaha asti iti jnayate. Kintu purvam kim asit iti na jnayate. There are two possibilities. Ay or av. लोपे कृते न ज्ञायते पूर्वं यकारः आसीद्वा वकारः आसीद्वा इति। कथं तर्हि ज्ञायते? अय् अव्। वी ट्रै बोथ ऑप्शन्स। अय् इत्यस्ति चेत् तत्र स्थानी किं भवति? अयादेशः भवेत् चेत् पूर्वं कः वर्णः भवेत्? ए। गृहे। गृहे इति भवेत्।
अवादेशः भवेत् चेत् तत्र कः स्थानी भवेत्? ओ गृहो. ओ सम्यक्. So गृहे आसीत् is one option, गृहो आसीत् is the other option. Which is the correct option? गृहे आसीत्. गृहे आसीत्, because गृहो is not a valid word, right? गृहं गृहे गृहाणि. So गृहे आसीत् इत्येव शुद्धम्. अतः यत्र yes, in the house, he was in the house. उत्तमम्. So यदा लोपः कृतः अस्ति तत्र ऑप्शन द्वयं भवितुम् अर्हति, पूर्वं यकारः वा वकारः वा इति. So we can try both options. तदा किं शुद्धम् इति ज्ञायते. सामान्यतः पदमेव भवति, पदान्ते एव लोपः, अतः भिन्नं भिन्नं पदं. तत्र किं पदम् इति अस्माभिः वक्तुं शक्यते. अत्र तु यकारः लोपशाकल्यस्य इत्यनेन लुप्तः, तस्य स्थानी गृहे आसीत् इति सन्धिच्छेदः. ओके, अग्रे गच्छामः. उमा के. अस्तु जी, नमस्कारः. नमस्ते. राम लक्ष्मण अग्रतः भिन्न भिन्न पदम् अस्ति, अतः लोपः अभवत्. वकारस्य लोपः. राम लक्ष्मणाव आव आदेशस्य स्थाने औ. राम लक्ष्मणौ अग्रतः. सम्यक्. रामलक्ष्मणौ अग्रतः. अत्रापि द्वयम् आय् आव् इति द्वयं भवितुम् अर्हति. आय् अस्ति चेत् स्थानी ऐकारः. So you have the option of choosing between Ramalakshmanai agratah or Ramalakshmanau agratah. Obviously Ramalakshmanau is the correct answer. So Ramalakshmanau agratah. Avadeshah tatra vakarasya lopah. सम्यक्. शिखर गौर. You have muted yourself. धन्यवादः. अत्र पदद्वयम् अस्ति. तर्हि लोपशाकल्यस्य सूत्रस्य प्रभावः अस्ति. एते एतय अय आदेशः भवति ए स्थाने. एते इच्छन्ति. सम्यक्. एते इच्छन्ति. अय अयादेशस्य एकारः. यदि if this were vakara, the split would be eto icchanti. We know that eto is not a valid word. अतः एते इच्छन्ति इत्येव शुद्धम्. किन्तु भगिनी एतः स्थाने एतो लिखितुं शक्नोमि. एतः कुत्र? यदा विसर्गे एतो भविष्यति. एतः स्थाने एतः विसर्गे स्थाने ओ. कस्य? एतः. यतः स्थाने यतो. एतः इति अस्ति चेत् भवति. एतः इत्युक्ते एतो न भविष्यति. एतो न भवति. तादृशं पदं नास्ति किल. धन्यवादः. पदमस्ति वा न वा इति. यदि पदमस्ति तर्हि भवितुम् अर्हति, तादृशं पदं नास्ति. अहं न जानामि. अहं तु शेषावस्थायाम् अस्मि. अहं न जानामि. न चिन्ता नास्ति. अस्तु. राधाकृष्ण हेगडे. मते ए. मते इति स्थिते एकारस्य स्थाने अय आदेशः भवति.
सम्यक् अतः मतये भवति। मतये उत्तमम्। अत्र एकमेव पदम्, अतः लोपः नास्ति। सम्यक्। पद्मश्री पीसी। नमस्ते भगिनी। कट्टे उपवेशनं द्वे पदे सो कट् उपवेशनम् इति अयादेशस्य स्थाने एकारः। कटे उपवेशनम्। सो कटे कटः अमाट् कटे उपवेशनम्। सम्यक्। अग्रिमम् जिष्णु सुबेदी। नमामि। नमस्कार। श्रूयते वा? श्रूयते। वन इति न प्लस अ ऐ उत अव ऐ स्थाने ए स्थानी भवति इति कारणेन वने इति। सम्यक्। वने इति अयादेशः वनय इति। सम्यक्। अग्रे गणपति स्वामी। अत्र भवनं भू प्लस् अनम् अत्र अवादेशस्य स्थानी भू भवति, अतः भवनम् इति। भू इति पृथक् पदं नास्ति खलु? उत्तरं किं? भू वा? भौ न ओ भो प्लस् अनं। क्षम्यतां। सम्यक्। भो प्लस् अनं भवनम्। अवादेशः तस्य स्थानी ओकारः। भो अनं भवनम्। अत्र एकः सन्देहः अस्ति। अत्र यदि एकम् एव पदम् अस्ति अन्यत् पदं नास्ति चेत् किं द्वौ अपि पदं भवेत् खलु? यदि एकमेव पदम् अस्ति द्वयोर्मध्ये, द्वे अपि पदं भवेतां किम्? द्वयमपि पदमेव भवति किल? नो चेत् प्रकृतिः प्रत्ययः भवति, नो चेत् उभयं पदं भवति। परन्तु मम प्रश्नः तु एकमेव पदमस्ति द्वयोर्मध्ये, अन्यम् एकं पदमस्ति एकं पदं नास्ति इति चेत् किं? तथा न भवति किल? तदेव। तथा न भवति। अस्तु। एकं पदं चेत् उभयं पदं भवेत्, नो चेत् प्रकृतिः प्रत्ययः इति भवति। उभयोः पदत्वं नास्ति। अस्तु अस्तु, धन्यवादः। So the question was, can one of them be a pada and the other not a pada? See, a pada means you cannot add a further apada to it. So you will have two different words, or it will be a single word with the prakriti pratyaya split. Okay. Agre dva atra Venkata Subramanian Jagannathan. नमस्ते। द्वा अत्र द्वौ योग अत्र औकारस्य स्थाने आव् भवति। द्वावत्र। सम्यक्। सो द्वौ अत्र द्वा अत्र आवादेशः वकारस्य लोपः। उत्तमम्। अग्रे शारदा जी। विष्ण इह अत्र लोपः शाकल्यस्य इति सिद्धमस्ति।
विष्णो इह विष्णो विष्णु विष्णु ओकारः अस्ति अत्र वकारस्य लोपः अभवत् विष्णु अव् इति आसीत् वकारः लोप विष्णु इह इति भवति विष्णविः विष्णु इह सम्यक् विष्णविः अन्तिमम् उत्तरं किं व्हाट इज द स्प्लिट विष्णो इह हा अवादेशः सो विष्णो इह राइट सो विष्णो इह इति उत्तरं सम्यक् so basically as somebody said if there is a hrasva akara yatra lopah asti tatra hrasva akarah asti tatra sambhavadvayam either a or o so you can try vishne or vishnu so vishne iti padam nasti vishnu iti padam asti atah vishnu iha ityeva shuddham yatra tu dirghah akarah shruyate tatra ay av ubhayoh sambhavah asti tatra dvai or dvau ubhayam bhavitum arhati so dvai iti nasti padam dvau ityeva padam ityatah dvau atra ityeva shuddham okay tatra vano iha iti vano iti nasti vanam ityeva napumsakalinge shabdah atah vano iti na bhavati yadi yadyapi pullinga shabdah asti यत्र इकारः अस्ति तत्र ओकारादेशः न भवति विसर्गस्य उत्वं कुत्र भवति अकारे परे ह्रस्व अकारे परे भवति अथवा मृदुव्यञ्जने परे भवति इकारे परे विसर्गस्य उत्वं न भवति अतः वनो इति न शुद्धं वनो इह अथवा वनो इति वने इति इत्येव शुद्धम् अस्तु वर्गः समाप्तः प्रश्नाः सन्ति चेत् पृच्छन्तु we have already crossed 5 minutes हा अखिला भगिनी अस्तु महोदय मम एकः एव संशयः अस्ति अत्र लोपः शाकल्यस्य इत्यत्र उपधायाम् अकारः अस्ति चेत् लोपः भवति इति सूत्रं वदति परन्तु विकल्पेन अपि सर्वत्र अकारः अस्ति वा न वा तदापि वयं वकारस्य यकारस्य लोपः कुर्मः खलु लोपः शाकल्यस्य इत्यनेन सूत्रेण न कुर्मः कुत्र कुर्मः अत्र उदाहरणार्थम् इदानीं द्वा अत्र इत्यत्र उपधायाम् आ इति श्रूयते खलु अ इत्युक्ते किम् अणुदित्सवर्णस्य चाप् प्रत्ययः अकारः सर्वान् ह्रस्वमपि बोधयति दीर्घमपि बोधयति व्याकरणे विशेषनिर्देशः नास्ति चेत् तत्र ह्रस्वः दीर्घः इति भेदः नास्ति ओ अस्तु सवर्णग्रहणं भवत्येव अ इत्युक्ते आकारः अपि अस्तु धन्यवादः महोदय डायकः इत्यस्य कः अर्थः इति केनचित् पृच्छ्यते डयते इति डायकः कश्चित् पक्षी दट् विच् फ्लैस् or he who flies ityarthah yatha nayati iti nayakah dayate iti dayakah अस्तु अन्ये केऽपि प्रश्नाः सन्ति वा कामेश्वरी केएस प्रश्नः अस्ति वा अत्र नमस्ते भगिनी अत्र वट इति प्रश्नं भवति वा तत्र वट इति वटवृक्षः भवति अत्र प्रश्नः तु वटो आगच्छति वटो आगच्छ अत्र वटो इत्यत्र वटौ इत्यस्य सम्बोधनमेव यतोहि वटः प्लस् आगच्छ इत्यस्ति चेत् तत्र वट आगच्छ इत्येव भवति न तु वटो आगच्छ इति उत्वं विसर्गस्य उत्वं ह्रस्व अकारे परे यथा रामो अस्ति रामः अस्ति रामोऽस्ति
अथवा रामः गच्छति रामो गच्छति उत्वं विसर्गस्य ह्रस्व अकारे परे भवति अथवा मृदुव्यञ्जने परे भवति। अत्र आगच्छ इत्यस्ति चेत् वटः इत्यस्य वटो इति न भवति। धन्यवादः। अस्तु तर्हि मङ्गलं कुर्मः। श्वः वर्गे मिलामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। धन्यवादः।